वशिष्ठादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान्। गोविन्द गोविन्द गोविन्द। अस्य श्रीभगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे कृष्णाकावेर्योर्मध्यदेशे आदिवराहक्षेत्रे सुवर्णमुखरी उत्तरदिग्भागे पद्मसरोवरितीर्थसमीपे शुकपुरि अग्रहारे अस्मिन् आलये वर्तमाने व्यवहारिक चान्द्रमानेन प्रभवादिष्टिस्त्री विजयाभ्युदय नाम संवत्सराणामध्ये मङ्गलकरशोभकृतनाम संवत्सरे उत्तरायणे शिशिर ऋतौ फाल्गुनमासे शुक्लपक्षे चवित्यां शुभदितौ वासराहां लक्ष्मीवासरयुक्तायाम् अपभरणी नक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभदितौ श्रीभगवदाज्ञया भगवत्प्रीत्यर्थं श्रीमन्नारायणप्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रियपदे पुरुषोत्तमस्य अगणितानेककल्याणगुणगणैकदानस्य अपारकारुण्यसौशील्य सौहार्द सौन्दर्य वात्सल्य ऐश्वर्यमहोददे जगद्रक्षणार्थम् अवतीर्णस्य श्री श्रीनिवासस्वामिनः दिव्यमहिष्याः जगत्कारणभूतायाः श्रीपद्मावतीनायक्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं विशेषतः యజమానస్య గోత్రోద్భవస్య. అందరూ మీ యొక్క గోత్రము, మీ పేరు, మీ భార్య పేరు, పిల్లల పేర్లు అంతా ఒకసారి స్మరించుకోండి, సంకల్పం చేసుకోండి. எல்லாரும் உங்கள் பேர், நட்சத்திரம், கோத்திரம், உங்கள் ஆற்றுல இருக்கிறவா பேர் எல்லாமே ஸ்மரணை பண்ணிக்கோங்க. आपका गोत्र नाम स्मरण कीजिए, घरवाली के नाम और सब बच्चों का नाम भी स्मरण कीजिए, संकल्प कीजिए। मम చెప్పండి, మమ बोलिए। మమ క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ధన కనక వస్తు వాహన అభివృద్ధ్యర్థం महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं प्राप्तितलक्ष्मी चिरकाल संरक्षणार्थं అప్రాప్తిత లక్ష్మీ ప్రాప్త్యర్థం. మీరు దేనికోసమైతే ఈ కళ్యాణోత్సవాన్ని, ఈ సేవను సమర్పిస్తున్నారో, అమ్మవారికి చేయిస్తున్నారో ఆ యొక్క సంకల్పాన్ని ఒకసారి స్మరించుకోండి, సంకల్పం చేసుకోండి. పిల్లల కళ్యాణం కానీ, మీ యొక్క లక్ష్మీ కటాక్షం కోసం కానీ, అనుగ్రహం కోసం ఏదైనా కానీ మీరు ఒకసారి స్మరించుకోండి. విశేషంగా எதனால் நீங்கள் இந்த கல்யாணோற்சவத்தை பண்ணுறீங்களோ அந்த சங்கல்பத்தை ஒரு வாட்டி தாயாருக்கு விஜ்ஞாபனம் பண்ணுங்கோ. जिस कामना के लिए आप ये कल्याणोत्सव कर रहे हैं उस कामना को एक बार स्मरण कीजिए, संकल्प कीजिए। చెప్పండి, మమ మనోభీష్ట ఫలసిద్ధ్యర్థం महालक्ष्म्याः परिपूर्ण कृपाकटाक्ष सिद्ध्यर्थं श्री अलर्मेल्मंगा समेत श्रीनिवासस्वामिनः नित्यकल्याणमहोत्सवम् आचार्य अनेन सहायेन कारयिष्ये वयं कुर्मः। भगवतो बलेन भगवतो वीर्येण. ఒక గంట సేపు అమ్మవారి యొక్క కైంకర్యం ఉంటుంది ఇక్కడ, కళ్యాణోత్సవ కైంకర్యము. లౌకికమైన విషయాలను దూరంగా పెట్టి భగవంతుడిపైన ధ్యానంతో అమ్మవారి యొక్క కైంకర్యాన్ని వీక్షించి అమ్మవారి యొక్క కరుణా కటాక్షాలను పరిపూర్ణంగా పొందాలని కోరుకుంటున్నాను. ఓం ఇందీవరేక్షణాయై నమో నమః. శుభోదయం. అభివృద్ధిని కలిగించేటువంటి శ్రీ శోభకృనామ సంవత్సరం, ఉత్తరాయణం, శిశిర ఋతు, ఫాల్గుణ మాసంలో శుక్లపక్షం నడుస్తూ ఉండగా చక్కగా చవితి తిథిపూర్వకంగా సాగుతున్నటువంటి చక్కని లక్ష్మీవారం అనబడేటువంటి బృహస్పతివారం గురువారన్నారు. అదిగో పద్మకాసారగత అందమైనటువంటి వికసించినటువంటి పద్మవనంలో ఆవిర్భవించినటువంటి అద్భుతమైన పద్మావతి దివ్యమూర్తి విశాలమైనటువంటి తమ కన్నులతో విశ్వాన్నంతా కూడా ఆనందదాయకంగా మారుస్తున్నటువంటి ఆనందస్వరూపిణి అమ్మవారు మాతృమూర్తి తమ తిరుచ్చుకనూరు గర్భాలయం తిరు కళ్యాణ మండపంలో అదిగో అందమైనటువంటి స్ఫురద్రూపంతో అద్భుతమైనటువంటి వధువుగా అంగరంగ వైభోగంగా పరాక్రమాది విశేషాలతో ప్రకాశించేటువంటి రాజకుమారుడుగా తమ ప్రసాదాన్ని అనుగ్రహాన్ని విశ్వానికి అందిస్తున్న స్వామి హస్తపద్మాన్ని అందుకునేటువంటి శుభంకరమైనటువంటి క్షణాలు. ఇందీవరిక్షణాం కామకోదండభ్రువమీశ్వరీ తిలప్రసవ సంస్పర్థినాసికాలంకృతాం శ్రియం. అమ్మవారి యొక్క ఆవిర్భావమైన తరువాత ప్రస్ఫుటమైనటువంటి ఆమె యొక్క ముగ్ధమోహన ఆ కళ్యాణ రూపాన్ని అభివర్ణిస్తూ పెద్దలు ఆమెను ప్రార్థిస్తూ అంటారు, అమ్మా చక్కగా వంచినటువంటి మన్మథుడి యొక్క విల్లులాగా ప్రకాశిస్తున్నటువంటి అందమైనటువంటి కనుబొమ్మలతో విశాలమైనటువంటి కన్నుల నుంచి జాలువారేటువంటి అద్భుతమైన శృంగార బాణాలు లాంటి వాటితో ఆ స్వామి యొక్క హృదయాన్ని ఆకర్షించినటువంటి అద్భుతమూర్తి, విశాలమైన తామరరేకుల వంటి కన్నులతో మొత్తం పద్మేక్షణ, పద్మముఖి, పద్మనాభప్రియ, పద్మిని అని అన్నీ పద్మంతో సమమైనటువంటి అవయవ విశేషాలతో తన ఆవిర్భావ విశేషాన్ని చక్కగా తెలియజేస్తున్నటువంటి మూర్తి, చక్కగా మెరుస్తున్నటువంటి నువ్వు పువ్వు లాంటి అందమైనటువంటి నాసిక మీద ముక్కు కొసలో అలంకరించబడినటువంటి వజ్రాల కాంతులు మెరుస్తున్నటువంటి ఆ ముక్కు పుడకతో అమ్మ అదిగో తమ యొక్క స్వర్ణ సింహాసనం మీద చక్కగా స్థితిని పొందుతూ సద్రూపంగా ఉన్నటువంటిది ఆమె. అందుకనే ఆమెకు సచ్చక్తి అని పేరు. పరమాత్మ విశ్వవ్యాపకంగా ఉంటే ఆ విశ్వవ్యాపకమైన పరమాత్మలో ఉన్న శక్తి సత్శక్తి, ఆయనలో ఉన్నటువంటి చిచ్చక్తి సత్శక్తి జడశక్తిగా ఇక్కడ విశ్వరూపంలో కనబడుతుంది. అది ఆశ్చర్యం. ఆయన మహామాయావి, మహా ఐంద్రజాలికుడు. ఐంద్రజాలికుడికి గుర్తింపు ఐంద్రజాలికుడిలో ఉండే శక్తి. కాబట్టే ఆయన శక్తి లేకుండా ఉండడు. శక్తి వదిలి ఉండడు ఆయన, శక్తి ఆయనను వదిలి ఉండదు. ఎలాగైతే లోకంలో ఇంద్రజాలకుని శక్తి ఐంద్రజాలకుని వదిలి ఉండదో, ఐంద్రజాలకుడి శక్తి బయటపడకుండా లోపల దాగి ఉంటే ఆయనకు పరమాత్మ అని పేరు. ఆయన శక్తి బయటికొచ్చి కనబడితే ఈశ్వరుడు అనే పేరు. ఇది శాస్త్రం చెప్పేటువంటి మాట. పరమాత్మ అనేటువంటి మాట, శక్తి లేనటువంటి పరమాత్మ లేడు. శక్తి లేకపోతే పరమాత్మకు అసలు గుర్తింపు లేదు. గుర్తింపు ఆ అనేటువంటిది ఏదైతే ఉందో ఉనికి, ఆ ఉనికి అనేదాన్ని సత్ అంటుంది శాస్త్రం. ఆ సత్తే అమ్మవారు. ఆ అమ్మవారైనటువంటి సత్తే ఆకాశ రూపంలో ఉంది. ఆకాశ రూపంలో ఉండి మొత్తం విశ్వాన్నంతా కూడా తనలో దాచుకుంటోంది. తానే మారుతోంది, ఆ రూపంలో తానే ప్రకాశంగా కనబడుతోంది. అటువంటి ఆ దివ్య రూపాన్ని మంత్రశక్తి రూపంలో ఇక్కడ మంత్రశక్తిగా ఈ స్థానంలో తిరుచ్చుకనూరు పద్మకాసారం పద్మ సరోవర తీరంలో ఆయన సగుణ రూపంలో తాను చక్కగా వచ్చి మంత్రశాస్త్రానికి తాను ఆధారంగా నిలిచి మంత్రస్వరూపంగా మంత్రస్వరూపిణిగా తన శక్తిని ఆవిష్కరించారు. అదిగో అటువంటి శక్తే ఇప్పుడు మనం స్వర్ణ సింహాసనం మీద అందమైన అద్భుతమైన శృంగార రూపిణిగా అమ్మవారిగా చూస్తున్నాం. ఆమె వివాహాన్ని దర్శిద్దాం, అనుగ్రహం పొందుదాం. గోవింద. समर्थकिन्तुनः देवैर्देवैः समाभृताः स्वस्तिगणैः सुदुघाहि घृतश्च्युतः सम्भृतो रसः ब्राह्मणे सुमृतगं हितेन देवा पवित्रेण आत्मानं पुनते सदा सहस्रधारेण पावमान्यः पुनन्तु मा प्रजापत्यं पवित्रं सदाद्यामगं हिरण्मयं तेन ब्रह्मविदो वजां रोदं ब्रह्म पुनीमहे सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या राजा अप्रवृणाभिः पुनातु मा वेदामोर्जयन्त्या पुनातु भूर्भुवः संयोरावृणीमहे यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ऊर्ध्वं पर्वते श्रियाणां वाते पर्जन्ये वरुणस्य सुष्मे अध्यैतद्भ्यः ओषधीभ्य इत्योषधीभ्यः वनस्पतिभ्य इति वनस्पतिभ्यः अधीति संभृतामति संभृतां तां नायुषं ऊर्जं दत्तामरुतः संवराणा इति संवराणाः अस्मन्ने क्षुत अमं ते सुगरुच्छतो यं विष्मः समुद्रस्य अवागया अग्ने परिदिव्यामसि पावकः अस्मभ्यमित्यस्मभ्यं शिवः भवाहिमस्य जरायुणा अग्ने परिदिव्यामसि पावकः अस्मभ्यमित्यस्मभ्यं शिवः भवा उपेते ज्मन्मे उपेते वेदसे अवतरमित्यवतरं नदीषु अग्ने पित्राम् अपाम् असि मण्डोगीताभिः गहिषा इमां नायक्यं पावकवर्णमिति पावकवर्णं शिवं हृदि पावकयन्त्या कृपा कामन्ने रुचे उषदाना भारुणा आतोर्वन्नेनायामन्ने एतदस्यानूरणे येतीया गृहेण चतुषाणः अजरः अग्ने पावकारोचिषा मन्द्रया देवाजिह्वया येति देवान् यक्षीता सह नः पावकादिदिवः अग्नेः देवान् इह येति वः उपेति यज्ञम् हविः जानः अपाम् इदं न्ययनमिति नि अयनं समुद्रस्य निवेशनमिति निवेशनम् अन्यं ते अस्मदेतवन्तो हे दयः पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवा नमः ते हरसे शोचिषे नमः ते अस्तु अर्चिषे अन्यं ते अस्मदेतवन्तो हेतयः पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवान् नृषद इति नृषदेवट् असुषद इत्यप्सुषदेवट् वनसद इति वन सदेवट् परिषद इति परिः सदेवटे सुवर्विद इति सुवः वटे ये देवाः देवानां यज्ञियाः यज्ञियानां संवत्सरेणमिति संवत्सरेणौ उपेति भागम् आसदे अहुदा दैत्याहुदा अदः हविषः। यज्ञे अस्मिन् स्वयं मधुना कृतस्य ये देवाः देवेषु अदिति देवत्वमिति देवत्वम् ये ब्रह्मणः पुरयेतार इति पुरः एतारः येभ्यः न ऋते पवते धाम किं चन न ते दिवः न पृथिव्याः इति स्नुषो प्राणदा इति प्राणादाः अपानदा इत्यपानादाः व्यानदा इति व्यानादाः चक्षुर्दा इति चक्षुहोदाः वक्षोदा इति वर्चहादाः परिबोधा इति परिवहादाः अन्यां देहे अस्मदेतबन्धो हेतयः पावकः अस्मभ्यमित्यस्माभ्यं शिवः भवा अग्निः दिग्मेन शोचिषा यगुंसते विश्वं निधि अत्रिणम् अग्निनहावगुंसते रयिं सा येना अनीकेन सुविदत्र इति सुविदत्रः अस्मै इति अष्टाः देवाने आयजिष्ठ इत्यायजिष्ठः स्वस्ति अदब्धः गोपाकिति गोपाः उदानः परस्वा इति परः वाः अग्ने द्युमदिति द्योमदे उता रेवते दितिः यः इमा विश्वा भुवनानि जुह्वते ऋषिः होता सदादेति सदादा पिता नः आसुषेत्रा आसुषा द्रविणम् इच्छमानः परमच्छद इति परमाच्छदः वरे येति विवेश विश्वकर्मेति विश्व मनसा यते विहाय इति विहायाः धाता विधातेति विधाता परमा उता सुन्दरगिति तेषाम् इष्टानि समिति इषा वदन्ति यत्र ऋषीनिति सप्ता ऋषीन् एकम् आहुः यः नः पिता जनिता यः विधातेति विधातायः नः सतः अभीयेति सत् जजानायः देवानां नामधा इति नामधाः एकः एव तं संप्रश्नमिति संप्रश्नं भुवनायन्ति अन्यात् ते येति अयजन्त द्रविणं समिति अस्मै ऋषयः पूर्वे जनितारः न भूना असोर्ता असोर्ता रजसः विमान इति विमाने ये भूतानि समगृण्वन्निति सम् अगृण्वन् इमानि नादं विदधायः इदं जजान अन्यत् युष्माकम् अन्तरं भवति भवति प्रावृता च असुदृप इत्यसुदृपः उक्षसा इत्युक्ता चरन्ति परादिवा परायण पृथिव्या परा देवेभिः असुरैः गुहायते गर्भं प्रथमं दध्रेः अपः यत्र देवाः समगच्छन्तेति स अगच्छन्त विश्वे ताम् इति गर्भं प्रथमं दध्रे अपः यत्र देवाः गच्छन्तेति साम् अगच्छन्त विश्वे अजस्य नाभौ अधीति एकम् अर्पितम् यस्मिन् इदं विश्वं भुवनम् अधीति विश्वकर्मेति विश्वकर्मा हि अजनिष्टा देवः आदेते सर्वः अभवत् द्वितीयः तृतीयः पिता जनिता ओषधीनाम् अपां गर्भं वेदे अदधाते पुरुत्रेति पुरोत्रा चक्षुषः पिता मनसा हि धीरः कृतम् येन इति अजनत् नन्नमाने इति यदा इत् अन्ताः अदृगं हन्त पूर्वे आत् इति द्यावा पृथिवी इति द्यावाः पृथिवी अप्रथेताः विश्वतश्चक्षुरिति विश्वतः चक्षुः उत विश्वतो मुख इति विश्वतः मुखः विश्वतः हस्त इति विश्वतः हस्तः उत उत विश्वतस्वादिति विश्वतः पादे समिति बाहुभ्यामिति बाहुभ्याः समिति समिति पदत्रैः द्यावा पृथिवी द्यावा पृथिवी जनयन् देवः एकः किंचित् आसीत् अधिष्ठानमित्यधि स्थानम् आरम्भणमित्यारम्भणम्। कतमते सुदेकेम् आसीदेयदि भूमिं जनयन् विश्वकर्मेति विश्वकर्मा आवीतीभ्याम् महिना विश्वचक्षा इति विश्वचक्षाः किं देवनमुखः वृक्षः वृक्षः आसीत् यदाः वा पृथिवी इति द्यावा पृथिवी निष्ठदक्षरदिने तदक्षो मनीषिणः मनसा वृक्षता यद् ओतद् यद् अध्यतिष्ठतित्यधि अधिष्ठते भुवनानि जगन्ने जाते ते धमानि परमाणि या अवमाया मध्यमा विश्वकर्मण्यति विश्वात्मन्ये उत इमा शिक्षा सखिभ्य इति सखेभ्यः हविषे सुधावैति स्वधावयं यजसातनुवं वाजः पतिं विश्वकर्माणमिति विश्वकर्माणम् उदये मनोयुजमिति मनः युजं वाजे अद्य विश्वसम्भोरिति विश्वम्भोवते रासकर्मेति साधुकर्माः विश्वकर्मन्निति विश्वकर्मन्ने हविषा वावधानः स्वयं यजस्रादनुवं पुषाणः मुख्यन्तो अन्ये अभिदः सपत्नाः इह अस्माकं मघवेति मुख्यभावाः सूरे अस्तो विश्वकर्मन्निति विश्वकर्मन् हविषा वर्धनेन त्रातारम् इन्द्रम् अरुणोः अवध्यम् तस्मै विषादमिति अनमन्तपूर्वेः अयम् उग्रः विहव्य इति विहव्यः यथा असत् समुद्राय वयुनाय सिन्धूनां पतये नमः नदीनां सर्वासां पित्रे भूत विश्वकर्मण इति विश्वकर्मणे विश्वा अमर्त्यं हविः उदिति एनम् उत्तरामित्युतोत्तरां नया अग्ने घृतेन आहुतेत्याहुतारायः पोषेण समिति सृजामृजयेति प्राजया च धनेन च इन्द्र इमां पतरामिति प्रातरां कृधि सजातानामिति सा जातानाहम् असदेवसी समिति एनं वर्चसा सजा देवेभ्यः भागधा इति भागधाः असते यस्य पुनः हविः गृहे तम् अग्ने वर्धया त्वं तस्मै देवाः अधीते प्रवर्ण अयं च ब्रह्मणः पतिः उदिति ऊर्ध्वा विश्वे देवाः अग्ने भरन्तो चित्तेभेसा नः भव शिवतम इति शिवातमः सुप्रतीक इति सुप्रतीकः विभावसुरिति विभावसुः पञ्चादिशः दैवीः यज्ञम् अवन्तो देवेः अपेते अमतिं दुर्मतिमिति दुर्मतिं बाधमानाः रायः वोषे यज्ञपतिमिति यज्ञपतिम् भजन्तीरित्या भजन्तीः रायः वोषे अधीति यज्ञः साधु समिद्ध इति स यद्धेः अग्नौ अधीति वामहानः सपत्र इत्युत्सात्रः एद्यः गृभीतः तप्तं घर्मम् परिगृह्येति परिगृह्य यजन्त ऊर्जायते यज्ञम् असमन्ता देवाः दैव्याय धत्रे दोष्ट्रे देवश्रीरिति देवा श्रीः श्रीमणा इति श्रीमणाः सदभया इति सदा परिगृह्येति परिगृह्य देवाः यज्ञम् आयन्मे सूर्यरश्मिरिति सूर्यरश्मिः हरिकेश इति हरिकेशः पुरस्तात् सविता ज्योतिः उदिति अयाने अजस्रं तस्य दोषा प्रसवमिति प्रसवं याति देवः सम्पश्यन्निति पश्यन्ने विश्वा भुवनानि गोपा इति गोपाः देवाः देवेभ्यः अध्वर्यन्तः सवित्रे सविता यजध्यै तुरीयः यज्ञः यत्र हव्येति ततः पावकाः आशिष इत्या। शिशाः नः जुषन्तां विमान इति विमानः एषः दिवः मध्ये आस्तेः आपप्रिवानित्यापप्रिवान् रोदसी इति अन्तरिक्षं सः विश्वाजेः अभीति चक्रेः राजेः अन्तरा पूर्वम् अपरं च हेतुम् उक्षा समुद्रः अरुणः सुवर्ण इति सुवर्णः पूर्वस्य पितुः यदि विवेश मध्ये दिवः निहित इति निहितः कृष्णिः अस्माभिति चक्रमे रजसः पाति अन्तौ इन्द्रं विश्वाः अविवृधन् समुद्रव्यजसमिति समुद्रा रथितममिति रथितमं रथीनां राजानां सत्पतिमिति सत्पतिं पतिं सुम्नहोरिति सुम्ना यज्ञः देवान् येति च वक्षते यक्षते अग्निः देवः देवान् येति च वक्षते प्रसवेनेति प्रासवेन उद्ग्राभेणेत्युद्ग्राभेण उदिति अथ सपत्नान् इन्द्रः मे निग्राभेणेति निग्राभेण अधरान् उद्ग्राभमित्युद्ग्राभं च निग्राभमिति निग्राभं च ब्रह्मा अविवधन् अथ सपत्नान् इन्द्राग्नि इतीन्द्रा मे शोचीनान् वीति अस्यताम् आसुः शिशानः वृषभः नायुग्मः घनाघनः शोभनः दर्शनीनां सङ्क्रन्दन इति स क्रन्दनः अनिमिष इत्यनिमिषः एकवीर इत्येक शतं सेनाः अजयत् साकम् इन्द्रः सङ्क्रन्दनेनेति सङ्क्रन्दनेन अनिमिषेणेत्यनिमिषेण जिह्नुना युत्कारेणेति युत्कारेण दृश्यवनेनेति दोचवनेन दृष्णुना तद् इन्द्रेण तत् साध्वं युधः नरः इषुहस्तेनेतिषु हस्तेन वृष्णा सह इषुहस्तैरितिषु हस्तैः सह निषङ्गिभिरिति निषङ्गिभिः वशीसग्रसृष्टेति स षट्टाः सह युधः इन्द्रः गणेन कचिदिति सकं सृष्टाचित् सोमवा इति सोमवाः बाहुसद्धीति बाहु ऊर्ध्वधन्वेत्योर्ध्वधन्वा प्रतिहिताभिरिति प्रतिहिताभिः अस्ता बृहस्पते परिदीदीयान् रथेन रक्षो हेति रक्षः अमीवान् अपबाधवान इत्यप बाधमानः प्रभञ्जन्निति प्राभञ्जन् सेनाः प्रपणैति प्रापणः युधा जगन् अस्माकं येति अवितारथानां गोत्रभिदमिति गोत्राभिदं गोविदमिति गोविदं वज्रबाहुमिति वज्रबाहुं जयन्तम् अज्म प्रपणन्तमिति प्राणन्तम् ओजसा इमं सजाता इति सा जाताः अन्विति वीरयध्वम् इन्द्रं सखायः अनुसमितिरभध्वं बलविज्ञाय इति बलविज्ञायः सविरः प्रवीर इति प्रावीरः सहस्वान् वाजी सहमानः उग्रः अभिवीर इत्यभिवीरः अभिसत्त्वेत्यभिसत्त्वा सहोजा इति सहः जाः जैत्रम् इन्द्ररथं येति तिष्ठा गोविदिति गोविदे इति गोत्राणि सहसा गाहमानः अदायः वीरः शतमन्यरिति सदा गोत्रमन्योः इन्द्रः दुश्च्यवन इति दोचवनः प्रतनाषाट् अयुध्यः अस्माकं सेनाः अवतो प्रेति युत्स्विति युतसो इन्द्रः आसां नेता बृहस्पतिः दक्षिणा यज्ञः। पुराः एतो सोमः देवसेनानामिति देव सेनानाम् अभिभञ्जतीनामित्यभिभञ्जतीनां जयन्तीनां मरुतः यन्तो अग्रे इन्द्रस्पृष्णः वरुणस्य राज्ञः आदित्यानां मरुतां श्रद्धा उग्रा महामनसामिति महामनसां भुवनच्यवानामिति भुवना शवानां घोषः देवानां जयता उदिति अस्साते अस्माकम् इन्द्रः समृतेष्विति समृतेषु ध्वजेषु अस्माकं याः ईशवः ताः जयन्तु। ఓం నమో భగవత్యై పుష్పసుందర్యై నమో నమః. సుస్నాతం పుష్పసురభికుటిలాలకబంధనాం పూర్ణేందుబింబవదనాం అర్ధచంద్రలలాటికా. చక్కగా పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి అనేక విధాలైనటువంటి వధూవర పూజలో భాగంగా వధూ పూజను స్వీకరిస్తున్నటువంటి మాతృమూర్తి మంత్రమూర్తి పద్మావతి అదిగో ఉదయం నుంచి అనేక విధాలుగా చక్కనైనటువంటి పరిమళభరితమైనటువంటి జలాలతో అమ్మవారిని స్నాపించి సుస్నాతాం చక్కగా స్నానాది అభిషేక విశేషాలతో సేదదీరినటువంటి మాతృమూర్తి అనేక విధాలైన పరిమళభరితమైన పుష్పాల యొక్క సమూహాలతో అలంకరించబడినటువంటి కిరీట విశేషంతో అందమైనటువంటి గాలికి ఎగురుతున్నటువంటి శిరస్సు శిరోజాలతో ముంగురులతో వికసించినటువంటి పూర్ణచంద్రుడిలాగా 16 కళలతో ప్రకాశించే చంద్రుడిలాగా వికసించినటువంటి కాంతితో కూడిన ముఖంతో చంద్రముఖి పూర్ణేందు బింబవదనాం ఎలాగైతే 16 కళలతో పూర్ణిమ నాడు చంద్రుడు ఎలాగైతే వెలుగుతుంటాడో సంపూర్ణ బింబంగా అలా వెలుగుతున్నటువంటి ముఖంతో అమ్మ అదిగో అందమైనటువంటి స్వరూపంతో నూతన వధువుగా వేదమంత్ర విశేషాలతో అనేక విధాలైనటువంటి ఉపచార విశేషాలతో కైంకర్యపురుల చేత ఆరాధించబడుతూ భక్తులను అనుగ్రహిస్తున్నటువంటి తల్లి మీకు నమస్సుమాంజలులు అంటూ భక్తులు ప్రార్థిస్తుండగా అదిగో ఘంటానాదాల మధ్య అమ్మవారు చక్కని పుష్పహార బంధాన్ని స్వామివారి హృదయంతో పొందినటువంటిదై అద్భుతమైనటువంటి తన యొక్క చిరునవ్వుల విశేషాలతో స్వామి హృదయాన్ని సంపూర్ణంగా ఆకర్షించి భక్తులను అనుగ్రహిస్తున్నారు. కుందకుట్మల దంతాళిం బంధూకాధర పల్లవాం దర్పణాకార విమల కపోల ద్వితయోజ్వలాం. అమ్మవారి యొక్క సౌందర్యం, ఎందుకంటే సౌందర్యానికి ఆమె ప్రతీక. సౌందర్యాన్ని గురించి చెప్పేటువంటి చక్కని సాముద్రిక శాస్త్రం ఎవరి మీద ప్రయోగించబడి ఎవరిని ఆదర్శంగా తీసుకొని చక్కగా వారిని ఉదాహరణగా చూపిస్తోందో అటువంటి శాస్త్రానికి తాను సౌందర్య శాస్త్రానికి అధినేత్రి కాబట్టే అంటారు. మెరుస్తున్నటువంటి చిరునవ్వుల కాంతులు దంతకాంతులు అన్ని వైపులా ప్రసరిస్తూ ఉండగా చాలా అద్భుతమైనటువంటి అందమైన ఎర్రని దొండపండు లాంటి పెదవితో మెరుస్తున్నటువంటి బుగ్గలు దర్పణాకార విమల కపోల ద్వితయోజ్వలాం రెండు వైపులా కూడా ఆ బుగ్గలు మెరుస్తూ ఉంటే అమ్మవారి యొక్క అందమైనటువంటి స్వరూపం స్వామికి ఆకర్షణీయంగా ఆయన హృదయం సంపూర్ణంగా ఆకర్షించబడి ఆమెతో మమైకమవుతున్నారు. స్వామి తాము తన్మయత్వాన్ని చెందుతున్నాడంటారు. అటువంటి తల్లి అదిగో స్వీకరిస్తున్నారు కళ్యాణం. గోవింద. ఘోషः ఉపప్రేతి ఇత జయత తదః శిరాः వः సంతో బహవः ఇంద్రः వः శర్మ యచ్చతు అనాధృష్యా ఇత్యనాధృష్యాः యథా అసద అవేతి సృష్టా పరేతి పదాశరవ్యే బ్రహ్మ సంసితేతి బ్రహ్మ పరసంసితా గచ్చ అమిత్రాన్ ప్రేతి విషమా येषाङ्कं चन उदिति शिशः मर्माणि ते वर्मभिरिति वर्माभिः చాదయామి सोमः त्वाः राजा अमृतेनाभीति वस्तामुरोरियः वरिवः ते अस्तो जयन्ताम् त्वाम् अन्विति मदन्तो देवाः यत्र बाणाः सम्पतन्तीति सम्पतन्ति कुमाराः विशिखा इति विशिखाः इव इन्द्रः नः तत्र वृत्रहेति वृत्राः वृत्राः विश्वाहेति विश्वहा శర్మ యచ్చతు प्राचीम् अन्विति प्रतिशमिति प्रादिशं प्रेतिः विद्वान् अग्नेः अग्नेः पुरो अग्निरिति पुरः अग्निः भव इह विश्वाः आशाः ध्यानः वीति बाहिवोर्जं नः धेहि द्विपद इति द्विपदे चतुष्पदकिति चतुः पदे क्रमध्वम् अग्निना नागं मुख्यं हस्तेषु बिभ्रतः दिवः पृष्ठं सुवः गत्वा मिश्राः देवेभिः आध्वं पृथिव्याः अहम् उदिति अन्तरिक्षं येति अरुहम् अन्तरिक्षात् दिवं येति अरुहं दिवः नागस्य पृष्ठात् सुवः ज्योतिः अगाहम् अहं सुवः यन्तः नावेति ईक्षन्ते येति द्यां रोहन्ति रोदसी इति यज्ञं ये विश्वतो धारमिति विश्वतः धारं सुविद्वागुंस इति सु विद्वागुं सः विते निर इति वीते निरे अग्ने प्रेति इहि प्रथमः देवयतामिति देवायतां चक्षुः देवानाम् उत मर्त्यानाम् यक्षमाणाः भृगुभिरिति भृगुभिः सजोषा इति सा जोषाः सुवः यन्तो यजमानाः स्वस्ति नक्तोषासा समनसेति सा मनसाः विरूपे इति विरूपे धापयेते इति शिशुम् एकं समीची इति यावाः क्षामा रुक्मः अन्तः विधि भाति देवाः अग्निं धारयन् द्रविणोदा इति द्रविणः दाः अग्ने सहस्राक्षेति सहस्राक्षा समोत्थन्निति निति शतामूर्धन् शतां ते प्राणा इति प्राणाः सहस्रम् अपाना इत्यपा अनाहासं सहस्रस्य रायः ईशिषे तस्मै ते विधेमा वाजाय स्वाहा सुपर्ण इति सुपर्णः असीकरुत् सुत्माने पृथिव्यां सीतापृष्ठे पृथिव्याः सीताभासा अन्तरिक्षं येति प्रणा ज्योतिषा दिवम् उदिति सभाना तेजसा दिशः उदिति दृगंहा आजुह्वान इत्या सुप्रतीक इति सुप्रतीकः पुरस्तात् अग्ने स्वां योनिं येति सीता साध्या अस्मिन् सधस्थ इति सधाथेः अधीति उत्तरस्मिन्नित्युदोदरस्मिन् विश्वे देवाः यजमानः च सीदता प्रेद्ध इति प्रायुधः अग्ने मे दीदिः पुरः नः अजस्रया सूर्म्या यविष्ठा त्वां दस्रन्तः उपेति यन्ति वाजाः विधेम ते परमे जन्मन् अग्नेः विधेम स्तोमैः अवरे सधाथ इति सधाथेः यस्मात् योनेः उदारिथेत्युत् आरिथ इति प्रेति त्वे इति हविगुंसि धुरेः समिद्ध इति साम् युद्धेः तां सवितुः वरेण्यस्याचित्रां येति अहं वृणे सुमतिमिति सुमतिं विश्वजन्यामिति विश्वजन्याम् अस्य कण्वः दुहते प्रपीनामिति प्रापीनां सहस्रधारामिति सहस्रधारां धाराहं पयसा महीं गां सप्तते अग्ने सगिति संविधः सप्त जिह्वाः सप्तार्षयः सप्ताधाम प्रियाणि सप्ताहोत्राः सप्तधेति सप्ताधात्वा यजन्ति सप्तायोनिः येति प्रणस्वाघृतेन ईदृङ् च अन्यादृङ् च एतादृङ् च प्रतिदृङ् प्रतिदृङ् च मिदः च संमित इति संमितः च सफला इति सफलाः शुक्रज्योतिरिति शुक्रा ज्योतिः च चित्रज्योतिरिति चित्रा ज्योतिः च सत्यज्योतिरिति सत्या ज्योतिः च ज्योतिष्मान् च सत्यः च ऋतपा इत्यर्था च अत्यगंहा इत्यति अगंहाः ऋतजिदित्यर्ताजित् च सत्यजिदिति सत्याजित् च सेनजिदिति सेनाजित् च सेना च अन्त्यमित्र इत्यन्ति अमित्रः च दूरे अमित्र इति दूरे अमित्रः च गणः ऋतः च सत्यः च ध्रुवः च धरुणः च धर्ता च विधर्तेति विधर्ता च विधारय इति विधारयः ईदृक्षासः एतादृक्षासः ओस्विति नः सदृक्षासः प्रतिसदृक्षास इति प्रति दृक्षासः येति इतनामितासः च संमितास इति संमितासः च नः ऊतये सभरस इति सभरसः मरुतः यज्ञे अस्मिन् इन्द्रं दैवीः विशः मरुता अनुवर्त्मान वर्त्मान इत्यनो वर्त्मानः यथा इन्द्रं दैवीः विशः मरुतः अनुवर्त्मान इत्यनो वर्त्मानः एवम् इमं यजमानं दैवीः च विशः मानुषीः च अनुवर्त्मान इत्यनो वर्त्मानः भवन्तु मोतस्य इव भवति प्रतीकं यद् वर्मी याति समदामिति सामदामुपस्थ इत्युपास्ये अनाविद्धये जनाविद्धया तनुवा जया त्वां सः त्वा वर्मणः विवर्तो धन्वनागाः धन्वना आजिं जये मा धन्वना तीव्राः समद इति सामदः जये मा धनुः शत्रोः काममित्यपाकामं कृणोति धन्वना सर्वाः प्रदिश इति प्रादिशः जये मा वक्ष्यन्ति इव इति येति गणीगन्ति कर्णं प्रियां सखायं परिषस्वजानेति परि स्वजाना योषा इव सिंहे विदते विततेति वितता अदिति धन्वन्ने इयं समने पारयन्ति ते इति आचरन्ति इत्याचरन्ति समना इव योषा माता इव पुत्रं बिभृतामुपस्थ इत्युपास्ये अवेति शत्रून् विद्यताम् संविधाने इति संविधाने आत्मि इति इमे इति विस्फुरन्ति इति विस्फुरन्ति अमित्रान् पक्वीनां पिता बहुः अस्य पुत्रः जिश्चा कृणोति समना अवगत्येत्यवागत्य इषुधिरिति शोधि सङ्गाः पृतनाः च सर्वाः पृष्ठे निनद्ध इति निनद्धः जगति प्रसूत इति प्रासूतः रथे तिष्ठन् नयति वाजिनः पुरः यत्र यत्रेति यत्र यत्र कामयते सुषारथिरिति सुसारथिः कामयते महिमानं पनायत मनः पश्चात् अन्विति यच्छन्ति रश्मयः तीव्रान् घोषान् कृण्वते वृषभानय इति वृषपानयः अश्वाः रथेभिः सह वाजयन्तः अवक्रामन्त इत्यपाक्रामन्तः प्रपदैरिति अमित्रान् क्षिणन्ति शत्रून् अनपाव्ययन्तः हविः अस्य नाम यत्र आयुधं आयुधमित्या निहितमिति निहितम् अस्य वर्म रथमुपेति शक्तं मा विश्वाहेति विश्वाः वयम् सुमनस्य माना इति सुमनस्य मानाः स्वादुषकं सद इति स्वादु पितरः वयोधा इति वयाधाः सुतगिति कृत्से सुतः शक्तिवन्त इति शक्तिवन्तः गभीराः चित्रसेना इति चित्रा इषुबला इति इषुबलाः अमृद्धाः वीरा इति। इति शतः वीराः उरवः व्रातसाः इति व्रातसाः ब्राह्मणासः पितरः सौम्यासः शिवे इति नः द्यावा पृथिवी इति द्यावा पृथिवी अनेहसा नः पातु दुरितादिति दुहितात् ऋतावृध इत्यर्थ वृधा रक्षामाकिः नः अघसकं स इत्यघा सकं ईशता सुपर्णमिति सुपर्णौ पस्ते मृगः अस्याः दन्तः गोभिः सन्नद्धेति सन्नद्धाः पतति प्रसूतेति प्रसूताः यत्र नरः इति इति च द्रवन्ति तत्र अस्मभ्यमित्यस्माभ्यम् इषवः शर्मायुगं सन्ने ऋजीते परीते नः अस्मा भवतु नः तनोः सोमः अदिति ब्रवीतु नः अदितिः शर्मा यच्छतो येति जङ्घन्ति सा नो येषां जघनाने उपेति अश्वाजनीत्यश्व अजनी प्रचेतस इति प्राचेतसः अश्वाने समत्रिति समत्सु दजा अहिः इव भोगैः परीति येति बाहोऽयायाः एति परिबाधमान इति परिबाधमानः इति हस्ताग्नः विश्वा विश्वावयुनानि विद्वान् पुमान् पुमागं साम्परीति पादो विश्वतः वनस्पते वेड्वङ्ग इति वेडो अङ्गः हि भूयाः अस्मत्सखेत्यस्मदे सखाः प्रतरण इति प्रतरणः सुवीर इति वीरः सुभिः सन्नद्ध इति सन्नद्धः अशिवीरस्वास्थातेत्यास्थाता ते जयतु चेत्त्वानि दिवः पृथिव्याः परीति उद्धृतमेत्युद्धृतं वनस्पतिभ्य इति वनस्पतिभ्यः आवृतमित्यावृतं सः अपाम् ओज्वानं परीति गोभिः आवृतमित्यावृतम् इन्द्रस्य वज्रं हविषा रथं यजा इन्द्रस्य वज्रः मरुताम् अनेकम् मित्रस्य गर्भः वरुणस्य सा इमां नः हव्यदातिमिति हव्यादातिम् कृशानादेवारथा प्रतीति हव्यागृभाय उपेति स्वासजा पृथिवीम् उदाद्यां पुरुत्रेति पुरुत्रा ते मनुतामिष्ठितमिति मिति वीक्षितौ जगते सा दुन्दुभेः सजोरिति साजोः देवैः दूराते श्रेयोऽवसीया यत्सम्भूतं भूतं यत्र केतुप्रभानाभा सम्भान् ज्योतिष्मागस्तेजस्वानादभक्त्यस्तपन्नभितपन् रोचमानः शोभन शोभमान कल्याणाः। పెంటి పోతులా గూరిచి పెళ్లి కొడుకు. ఇంటి పెరుగులా దొంగ పెండ్లి కొడుకు, భూమి పెంటి పోతులా గూరిచి పెళ్లి కొడుకు. గెంటులేని వెంకటగిరి మీదను వాడే, గెంటులేని వెంకటగిరి మీదను వాడే, అంట పెట్టుకున్నవాడు పెళ్లి కొడుకు. పెట్టని కోటిందరికి పెళ్లి కొడుకు, బొమ్మ పెట్టే నసురులకెల్లా పెళ్లి కొడుకు. పెట్టని కోటిందరికి పెళ్లి కొడుకు, బొమ్మ పెట్టే నసురులకెల్లా పెళ్లి కొడుకు. పెట్టని కోటిందరికి పెళ్లి కొడుకు, బొమ్మ పెట్టే నసురులకెల్లా పెళ్లి కొడుకు. कवीयः अपेति शेषाशत्रून् यदि कृन्दया बलं वोजः नायेति धानिरिति सनिः दुरितेति दुहोयिता बाधमानः अपेति प्रोत्सादुन्दुभे दुच्छुनान् इतः इन्द्रस्य मुष्टिः असि वेदकस्वा एति अमोह अज प्रत्यावर्तयेति प्रति आवर्तया इमाः केतुमदिति केतुमदे दुन्दुभिः वावदीति अश्ववर्णा इत्यश्ववर्णाः चरन्ति नः नरः अस्माकम् इन्द्ररथिनः जयन्तु। यत् अक्रन्दः प्रथमं जायमानः उद्यन्नित्युदयन् समुद्रात् उत वा पुरीषात् सेनस्य पक्षा हरिणस्य बाहु इति उपस्तुत्यमित्युपस्तुत्यं महि जातं ते अर्वन्यमेन दत्तं त्रितः येनम् आयुनक इन्द्रः येनं प्रथमः अधीते अधिष्ठते गन्धर्वः अस्य रसनाम् अगृह्णात् सूरात् अश्वं वसवः निरति अदष्ट असि यमः असि आदित्यः अर्वन् असि त्रितः मुख्येन व्रतेन असि सोमेन मजा विपृक्त इति विपृक्तः आहोते त्रीणि दिवि बन्धनानि त्रीणि ते आहो दिवि बन्धनानि त्रीणि अप्सित्य पुषु त्रीणि अन्तः समुद्रे उत इव मे वरुणः छंसि अर्वन् यत्र ते आहो परमं जनित्रम् इमा ते वाजिन् अवमार्जनानीत्यवार्जनानि इमा सभानां सनितो निधानेति निधाना अत्र ते भद्राः रसनाः अवश्यं मृतस्य याः अभिरक्षन्तीत्यभिरक्षन्ति गोपा इति गोपाः आत्मानं ते मनसा आराद् अजानाम् अवः दिवा पतयन्तम्। पतङ्गं शिरः पश्यं पथिभिरिति पथिभिः सुगेभिरिति सुगेभिः अरेणुभिरित्यरेणुभिः जेहमानम् पतत्री अत्र ते रूपम् उत्तममित्युत्तमम् अवश्यं जिगीषमाणम् इषायेति पदे गोः यदा ते मर्तः अन्विति भोगम् आनट् आत् इति ग्रसिष्ठः ओषधीः अजीगः अन्विति त्वाहारतः अन्विति मर्यः अर्वन् अन्विति गावः अन्विति भगः कनीनाम् अन्विति व्रातासः तव सख्यम् ईयो अन्विति देवाः ममिरे वीर्यं ते हिरण्यशृङ्ग इति हिरण्यशृङ्गः अयः अस्य पादाः मनोजवा इति मनः जवाः अवरः इन्द्रः आसीत् देवाः इति अस्याहविरद्यमिति हविः अद्यम् आयन्यः अर्वन्तम् प्रथमः अध्यतिष्ठदित्यधि अधिष्ठते ईर्मान्तास इतीर्मान्तासः सिलिकमध्यमास इति सिलिका मध्यमासः समिति सूरणासः दिव्यासः अत्याः कंसाः इव श्रेणिश इति श्रेणीः यतन्ते यत् आक्षिषुः दिव्याम् अज्वम् अश्वाः तव शरीरं पदकृष्णो अर्वन् तव चित्तौ वातः इव ध्रजिमाने तव शृङ्गानि विष्ठिते दिवि सिदा पुरुत्रेति पुरुत्रा अरण्येषु पुराणा चरन्ति उपप्रेति अगात् ससनं वाजी अर्वा देवद्रीजा मनसा देवद्री चेति देवद्रीजा मनसा दीध्यानः अजः पुरः नीयते नाभिः अस्य अन्विति पश्चात् कवयः यन्ति रेभाः उपाप्येति प्रेति अगात् परमं यत् सधत्समिति सधा अर्वान् अच्छा पितरं मातरं च अद्य देवान् जुष्टतम इति जुष्टतमः हि गम्याः अथ येति शास्ते दासुषे वार्याणि मानः मित्रः वरुणः अर्यमा आयुः इन्द्रः भुक्षा इच्छ्रभोक्षाः मरुतः परीति वाजिनः देवजातस्येति देवाजातस्य प्रवक्ष्याम इति प्रवक्ष्यामः विदथे वीर्याणि यत् निर्निजेति निहीर्यारेक्णसा प्रावृतस्य रातिं गृहीतां मुखतः नयन्ति सुप्राङ्गिति प्राक् अजः मेम्यते विश्वरूप इति विश्वरूपः इन्द्रापोष्णोरुधीन्द्रापोष्णोः प्रियम् अपीति एति पाथः एषः छागः पुरः अश्वेना वाजिना पोष्णः भागः नीयते विश्वदेव्य इति विश्वदेव्यः अभिप्रियमित्यभि प्रियं यत् पुरोडाशम् अर्वता त्वष्टा इत् सहस्रवसाय जिन्वति यत् हविष्यं ऋतुष इत्यतोषः देवयानमिति देवायानं श्रीः मानुषाः वरीति अश्वं नयन्ति अत्र भूष्णः प्रथमः भागः येति यज्ञं देवेभ्यः प्रतिवेदयन्निति प्रतिवेदयन् अजः होता अध्वर्युः आवया इत्यावयाः अग्निमिन्ध इत्यग्निम् इन्धः ग्रावग्राभ इति ग्रावाग्राभः उत सग्स्तासु विप्र इति सो विप्रः तेन यज्ञेन स्वरङ्कृतेनेति सो अलङ्कृतेन स्विष्टेनेति सो इष्टेन क्षणाः येति पुनध्वं इति युपरस्काः उत ये युपवाः इति युपवाहाः च शालं ये अश्वयुपायेत्यश्व तक्षति ये च अर्वते वचनं संभरन्तीति संभरन्ति उतो इति पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि। तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ఓ.